श्री गणेशाय नमः। भगवान श्री गणेश कहते हैं कि जो अपने मन में मेरा चिंतन करते हुए इन 21 श्लोकों का 21 दिनों तक प्रतिदिन 21 बार पाठ करेगा, उसके लिए तीनों लोकों में कुछ भी दुर्लभ नहीं रहेगा। वह मनुष्य असाध्य कार्य का भी साधन कर लेगा और सर्वत्र विजयी होगा। ओम श्री एकदंत शरणागति स्तोत्रम् देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकम् तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेश मभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिष्ठम् तमेकदन्तं शरणं व्रजामः समाधिसंस्थं हृदि योगिनं यम् प्रकाशरूपेण विभातमेतं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं प्रत्यक्षमायां विविधस्वरूपां स्ववीर्यकं तत्र ददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूत स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मप्रतीतिसंज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गुणेश्वरं यं गुणबोधितारं भजन्तमत्यन्तमजं त्रिसंस्थं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुषुप्तिसंज्ञं रचितं जगद्वै समानरूपं ह्युभयत्र संस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभान्तम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं बभूव सूक्ष्मं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वप्नं तपसा गणेश सुसिद्धरूपं विविधं बभूव।
सदैकरूपं कृपया च तेद्य तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन त्वया हृदि स्थं तथा सुसृष्टं जगदंशरूपं विभिन्न जाग्रन्मयमप्रमेयम् तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातं विलोकितं त्वत्कृपया स्मृतेन बभूव भिन्नं च सदैकरूपं तमेकदन्तं शरणं व्रजामः सदेव सृष्ट्वा प्रकृति स्वभावा तद्दन्तरे त्वं च विभासि नित्यम् धियः प्रदाता गणनाथ एक स्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्या स्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एक विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूमिजलेऽत्र संस्थे यदाज्ञया पः प्रवहन्ति नद्यः स्वतीर्थसंस्थश्च कृता समुद्र स्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था ददन्ति वै कर्मफलानि नित्यम् यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषधराधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरुर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्था यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः यदन्तरे संस्थितमेकदन्त स्तदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं य स्तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः।
गृत्समद उवाच एवं स्तुत्वा गणेशानं देवाः समुनयः प्रभुं तुष्णीं भावं प्रपद्यैव नन्द्रीतुरहर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीनां स्तवेन वै एकदन्तो महाभागो देवर्षिं भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सरसि गणाः किल वरदोऽहं वृणुतवो दास्यामि मनसिप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न संदेहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं कलत्रं धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राजबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं यः श्लोकानि वैकविंशतिं पठेच्च हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्या सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मभूता स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति च ॐ श्री मुद्गल पुराणे श्री एकदंत शरणागति स्तोत्रम् संपूर्णम् ओम श्री गणेशाय नमः। अगर आपको वीडियो पसंद आया हो तो हमारे चैनल को लाइक और सब्सक्राइब जरूर करें। धन्यवाद।